नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। कृष्णे स्थिता सर्वविद्या स्वरूपान्तां स्वागतां प्रणमामि। यह वयं क्षत्रि प्रत्ययान्त शब्दानां रूपाणि अथ च शानच प्रत्ययान्त शब्दानां रूपाणि पठितवन्तः। अद्य लृटः स्थाने यदा क्षत्रि प्रत्ययः शानच प्रत्ययः आदेशो भवति आदिष्टो भवति तदा तेषां रूपाणां कथं प्रयोगः भवति इति ज्ञास्यामः। पठ धातोः यदा लट् लकारः भवति लटः स्थाने क्षत्रि प्रत्ययः भवति तदा पठन् इति रूपम्। किन्तु एकम् अपरमपि सूत्रं वर्तते लृटः सद्वा। लृटः सद्वा लृटः स्थाने विकल्पेन सत्संज्ञकौ प्रत्ययौ भवतः। सत्संज्ञा भवति क्षत्रि प्रत्ययस्य सानच प्रत्ययस्य। तौ सत् तौ इत्युक्ते क्षत्रि सानचौ सत्संज्ञकौ स्तः इति सूत्रस्य अर्थः। तदानीं रूपं किं भवति? पठिष्यन् वदिष्यन् वद धातोः लृट् लकारे लृटः स्थाने लृटः सद्वा इति सूत्रेण क्षत्रि प्रत्यये रूपं भवति पठिष्यन्। वद धातोः लृट् लकारे कृते लृटः स्थाने क्षत्रि प्रत्यये आदिष्टे रूपं भवति वदिष्यन्। तर्हि पठ धातोः किं रूपं? वद धातोः किं रूपं? गम धातोः किं रूपं? कथ धातोः? तर्हि एकैकस्य रूपस्य प्रयोगं करिष्यामः।
पुल्लिंगे भवति पठ धातोः पठिष्यन्, क्री धातोः करिष्यन्, तर्हि करिष्यन् इत्यस्य रूपं भवत् शब्दवत्। रूपं चालयन्तु। पठ धातोः तस्य अर्थः का भवति? पठिष्यन् इत्यस्य भवन्तौ अत्र आगच्छेताम्, अत्र स्थानमस्ति। अग्रे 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 अग्रे। पठिष्यन् इत्यस्य प्रयोगः कथं भवति? हिन्द्यां पूर्वं वदन्तु। कः अर्थः? ज्ञायते? न ज्ञायते? पढ़ने वाला। पठिष्यन् इत्यस्य अर्थः पढ़ने वाला। राम पुस्तक पढ़ने वाला है। राम पुस्तक पढ़ रहा है, तदा रामः पुस्तकं पठन् अस्ति, किंतु राम पुस्तक पढ़ने वाला है। रामः पुस्तकं अस्ति, पठिष्यन् अस्ति। पठिष्यन् इत्यस्यैव अर्थः पढ़ने वाला। राम पुस्तक पढ़ने वाला है। होगा तदा, जब वाक्य में राम पुस्तक पढ़ने वाला होगा, तदा रामः पुस्तकं पठिष्यन् भविष्यति, किंतु राम पुस्तक पढ़ने वाला है। राम पुस्तक पढ़ने वाला होगा। राम पुस्तक पढ़ने वाला हो। हो संभावनायां स्यात्। रामः पुस्तकं पठिष्यन् स्यात्। राम पुस्तक पढ़ने वाला था। वाक्य प्रयोग क्रियते खलु। वह आने वाला ही था कि बारिश आ गई। मैं निकलने वाला ही था कि बारिश होने लगी। एवं वाक्य भाषायां प्रयोगः न क्रियते। आम न इति वक्तव्यं। क्रियते न वा? क्रियते। तर्हि तादृशस्थले श्यत्रि प्रत्ययान्त शब्द वस्तुतः अस्ति प्रत्ययः क्षत्रि एव, किंतु यतः लिटः स्थाने अयं क्षत्रि प्रत्ययः भवति, अतः स्यतासि लिटोः इति सूत्रेण अत्र स्य विकरणं जायते। तेन स्यत्रि भवति। स्यत्रि। अतः स्यत्रि शब्दान्त शब्दस्य रूपम् अथ च तस्य प्रयोगः भाषायामपि भवति। तस्य अर्थः बाला। बाला करिष्यन् इत्यस्य अर्थः। तर्हि एकस्य करिष्यन् इति शब्दस्य कति रूपाणि भविष्यन्ति?
वाक्ये वाक्ये यदि प्रयोगः कर्तव्यश्चेत् कति वाक्यानि भविष्यन्ति? न केवलं करिष्यन् इत्यस्य सः करिष्यन् वर्तते, सः करिष्यन् भविष्यति, सः करिष्यन् स्यात्, सः करिष्यन् अभवत्, सः करिष्यन् अभविष्यत्। तर्हि कति रूपाणि भविष्यति? केवलं करिष्यन् इत्यस्य पंच, सः इत्यनेन योज्यते तदा पंच, भवान् इत्यनेन योज्यते तदा पंच, पंचैव एवं खलु। तर्हि अहम् इत्यनेन योज्यते तदा अहं कार्यं करिष्यन् अस्मि, अहं कार्यं करिष्यन् भविष्यामि, अहं कार्यं करिष्यन् स्याम्, अहं कार्यं करिष्यन् आसम्, अहं कार्यं करिष्यन् अभविष्यम्, त्वं कार्यं करिष्यन् असि, त्वं कार्यं करिष्यन् स्याः, त्वं कार्यं करिष्यन् आसि, त्वं कार्यं करिष्यन् अभविष्यः। तर्हि पंच यदा सः इति कर्तृपदं भवति तदा एकं करिष्यन् इति शब्दम् आदाय कति रूपाणि? पंच। यदा भवान् कर्तृपदं भवति तदा पंच, अर्थात प्रथम पुरुष एकवचनस्य कर्तृपदं भवति तदा पंच, मध्यम पुरुषस्य त्वम् इति एकवचन संज्ञकः संज्ञकं कर्तृबोधकं पदं भवति तदा पंच, उत्तम पुरुषस्यापि अहम् इति कर्तृबोधकं एकवचन संज्ञकं यदि पदं भवति तदा पंच। तर्हि आहत्य एकं करिष्यन् इति शब्दमादाय कति वाक्यानि भविष्यन्ति? पंचदश एवं खलु। तर्हि पंचदश पुल्लिंगे, पंचदश स्त्रीलिंगे, पंचदश नपुंसकलिंगे, आहत्य कियत् रूपम् अभवत्? पंचचत्वारिंशत्। एवमेव करिष्यन्तौ, करिष्यन्तौ इति पुल्लिंगस्य पंचदश, तौ युवाम् आवाम् इति आदाय पंचदश, स्त्रीलिंगेपि क्लीवलिंगेपि इत्युक्ते पंचचत्वारिंशत्। तर्हि पंचचत्वारिंशत् योजितं पंचचत्वारिंशत् कियत् भविष्यति? 90। तदनन्तरं क्लीवलिंगेपि पंचचत्वारिंशत्। तर्हि पंचचत्वारिंशत् योजितं पंचचत्वारिंशत् योजितं पंचचत्वारिंशत् योजितं कियत् अभवत्? एकैकं शब्दमादाय एतावन्ति वाक्यानि भविष्यन्ति। इदं किमर्थं बोधयामि? यतोहि यदा भवन्तः अग्रे अध्यापकाः भविष्यन्ति खलु, सर्वत्र संस्कृतस्य किं वैशिष्ट्यं, संस्कृतस्य किं वैशिष्ट्यम् इति पृच्छन्ति खलु। इदमस्ति वाक्यदृष्ट्या वैशिष्ट्यम्। वाक्यदृष्ट्या इदं वैशिष्ट्यं वर्तते यत् एकं शब्दमादाय 50 वाक्यानि निर्मातुं शक्नुमः न वा? 150 वाक्यानि निर्मातुं शक्नुमः। यदि कश्चन केवलं क्री धातोः क्षत्रि प्रत्यये करिष्यन्, करिष्यन्तौ, करिष्यन्तः इति 3 शब्दान् जानाति
तदा सः 50 वाक्यानि निर्मातुं शक्नोति। तस्यैव पार्श्वे, पार्श्वे इत्युक्ते समीपवर्ती अस्ति कुर्वन्। कुर्वन् इत्यनेनापि 50 तर्हि 50 योजितं 50 300 एवं खलु। तद्वत् शानच् प्रत्ययः यत्र लटस्थाने भवति तत्रापि 50 पुनः स्यमान् अत्र भविष्यति तदा 50 तर्हि 300 योजितं 300 इत्युक्ते 600। युगपद 600 वाक्यानि, 600 वाक्यानि वयं ज्ञातुं प्रभवामः। रटनं विना, रटनस्य आवश्यकता नास्ति। कति शब्दाः भवन्तः कंठस्थीकृताः? 6 शब्दाः एवं खलु। कुर्वन्, कुर्वन्तौ, कुर्वन्तः, करिष्यन्, करिष्यन्तौ, करिष्यन्तः एवं खलु। अत्र क्लेशः भवति। तर्हि 6 शब्दाः यदि भवद्भिः स्मृता चेत् 600 वाक्यानि निर्मातुं शक्नुवन्ति। एवमेव अग्रे योज्यते चेत् एकस्य क्रिय धातुः केवलं यदि कृदन्ते प्रयोगं चिन्तयामश्चेत् 1000 वाक्यानि भवन्ति। 600 तु ज्ञातवन्तः एव खलु। एकस्य क्री धातोः प्रयोगः, प्रयोगं यदि चिन्तयामश्चेत् कति भविष्यन्ति? न्यूनातिन्यूनं 1000। कुतः? प्रश्नः कर्तव्यः खलु। कथं 1000 वाक्यानि भविष्यन्ति? तर्हि 600 तु कर्तृवाच्ये, 600 कर्मवाच्ये भवति न वा? तर्हि 600 योजितं 600 कियत् अभवत्? 1200 वाक्यानि अभवन्। तर्हि 1000 तु मया न्यूनम् उक्तम्। तर्हि केवलं 6 शब्दान् ज्ञात्वा एकस्मिन् दिने भवन्तः 1200 वाक्यानि ज्ञातुं ज्ञापयितुं च प्रभविष्यन्ति इति अस्ति अस्याः भाषायाः वैशिष्ट्यम्। अतः एव संस्कृत भाषा मातृभाषा वर्तते। यथा सर्वदुग्धापेक्षया मातुः दुग्धं सर्वोत्कृष्टम् अस्ति न वा? सर्वदुग्धापेक्षया मातुः दुग्धं शिशोः कृते सर्वोत्कृष्टं वर्तते। तद्वत् अन्य भाषापेक्षया संस्कृत भाषा सर्वोत्कृष्टा वर्तते। न केवलम् इदं कथन मात्रम्, अपितु भवन्तः ज्ञापयितुं शक्नुवन्ति, सिद्धं कर्तुं शक्ष्यन्ति यत् इयं भाषा सर्वोत्कृष्टा भाषा वर्तते। 6 शब्दान् उक्त्वा 1200 वाक्यानि यदा भविष्यन्ति तदा अन्यस्यां भाषायां तादृशं सामर्थ्यं न वर्तते अस्ति। अतः रात्रौ, दिवसे, मार्गे, कक्षायां यदा भवतां पार्श्वे समयः भवति तदानीं भवद्भिः चिन्तनीयम् इत्युक्ते एकैकं शब्दमादाय कति वाक्यानि भवितुमर्हन्ति इति चिन्तयित्वा तेषां वाक्यानाम् अभ्यासः करणीयः। एवं खलु।
यदा सर्वान् प्रत्ययान् पाठयिष्यामि तदा अहं वदिष्यामि यत् एकस्मात् शब्दात् 3,000 वाक्यानि निर्मातुं शक्ष्यन्ति भवन्तः। भवतां यावत् ज्ञानमस्ति तावता ज्ञानेनैव 3,000 वाक्यानि निर्मातुं शक्नुवन्ति एकं पुस्तकं स्यात्। कथं निर्मातुं शक्ष्यन्ति इति अहं ज्ञापयिष्यामि। इदानीं केवलं कुर्वन् करिष्यन् इति शब्दमादायैव अस्माभिः चर्चा कृता। तर्हि कियत् वाक्यानि अभवन्? एवमेव अग्रे अक्तः प्रत्ययः वर्तते। अक्तः तु प्रत्ययः अस्ति न वा? तर्हि तत्रापि 1200 1200 योजितं 1200 2400 2400 वाक्यानि तु एवमेव भवन्तः अजानन् जान गए वक्तुं प्रभवन्ति न वा? अतः अभ्यासः सम्यक्तया दृढ़तया अस्याः भाषायाः अभ्यासः करणीयः। तर्हि आगच्छन्तु महता उत्साहेन वयम् अभ्यासं कुर्मः। तर्हि करिष्यन् इत्यस्य भाषायां प्रयोगः कथं भवति? आपने बोलेन करिष्यन् एटा प्रयोग कई दिके होबो ना? भाषायां प्रयोग कई दिके होबो? हिंदी में बोलिए। আপনি বাংলা বলতে পারে না? আপনার ওটা বুঝতে পারলাম না কথাটা। বলেন। আপনার বাংলাটা বুঝতে পারলাম না। আমি বুঝি, বলেন আপনি। বলেন। আমি কাজটা করব। কাজটা করব না, এটা ভাষা বাংলা ভাষা দিকে আমি কাজটা করব, এটা সংস্কৃত ভাষা দিকে अहम कार्यं करिष्यन् अस्मि अस्य अयम् अनुवादः भविष्यति। एवं मैं कार्य करने वाला हूं। আমি কাজটা করতে যাব। तर्हि तस्य कृते संस्कृते प्रयोगः हम कार्यं करिष्यन् भविष्यामि। अहम कार्यं करिष्यन् भविष्यामि। एवं खलु? तर्हि एकं करिष्यन् इति शब्दमादाय अग्रे विचारः क्रियते। तर्हि भवन्तः वदिष्यन्ति सः कार्यं करिष्यन् अस्ति, भवन्तः तौ कार्यं करिष्यन्तौ स्तः, ते कार्यं सन्ति। एवं खलु? तदनन्तरं कार्यं करिष्यन्तं छात्रम् अहं पश्यामि। कार्यं करिष्यन्तौ छात्रौ सः पश्यति। कार्यं क्रमेण केवलम् एकः एव कर्ता स्यात् तथा न। कः क्रमः भविष्यति? सः कार्यं करिष्यन् वर्तते। भवन्तः किं वदिष्यन्ति? ते कार्यं करिष्यन्तः सन्ति। इदानीं पश्यामि इति अनुक्त्वा सः कार्यं करिष्यन्तं छात्रं पश्यति। भवन्तः तौ कार्यं करिष्यन्तं छात्रं पश्यतः।
ते कार्यं करिष्यन्तम् अग्रे भवन्तः त्वं कार्यं करिष्यन्तं छात्रं पश्यसि एवं खलु सर्वाणि कर्तृबोधकानि पदानि सर्वाणि कर्तृबोधकानि पदानि प्रयुज्य वाक्य निर्माणं कर्तव्यम् एवं खलु तर्हि अहम अहम इति एकमेव पदं मास्तु अहम आवाम वयम इति क्रमेण एते द्वितीयायां विभक्तौ यदि सह तच्छब्दस्य प्रयोगं कुर्वन्ति चेत् तृतीयायां विभक्तौ भवन्तः अस्मत् शब्दस्य युष्मत् शब्दस्य वा प्रयोगं करिष्यन्ति एते पुनः अस्मत् शब्दस्य युष्मत् शब्दस्य वा प्रयोगं करिष्यन्ति यथा तच्छब्दस्य प्रयोगः जातः तदनन्तरं युष्मत् शब्दस्य तदनन्तरं अस्मत् शब्दस्य इति कर्तृबोधकानां सर्वेषां शब्दानां प्रयोगः भविष्यति एवं खलु तर्हि द्वितीया विभक्तौ तच्छब्दस्य प्रयोगं कृत्वा वाक्य निर्माणं कुर्वन्तु भवन्तः न इदानीं कार्यं करिष्यन्तं छात्रं सह पश्यति हाँ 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 पश्यतः भवन्तः किं न न त्रुटि जाता वाक्ये एते स्वकीयां त्रुटिं स्वयमेव एते मार्जयिष्यन्ति कुत्र त्रुटि जाता बहुवचने प्रयोगः कर्तव्यः वर्तते खलु तर्हि बहुवचने वाक्य प्रयोगः क्रियताम् करिष्यन्तं न इदानीं सः इति कर्तृबोधकस्य पदस्य प्रयोगः जाता तौ इत्यस्यापि जाता ते इत्यस्य करणीयः प्रयोगः ते कार्यं करिष्यतः छात्रान् पश्यन्ति पश्यतः वयं कार्यं करिष्यामः पश्यामः पूर्ववाक्ये भवद्भिः त्रुटि कृता यतैः अहम् इति कर्तृवाचकस्य पदस्य प्रयोगः कृतः खलु तर्हि भवद्भिः आवाम् इति कर्तृवाचकस्य पदस्य प्रयोगः करणीयः आसीत् अतः विचिन्त्य करणीयम् इदानीं तृतीयायां विभक्तौ कार्यं करिष्यता छात्रेण सह सह गच्छति अस्तु तौ गच्छत इति वक्तव्यमासीत् अतः बुद्धौ स्थापयन्तु किं मया प्रयोक्तव्यं वर्तते कार्यं करिष्यता इदानीं तौ इत्यस्य कर्तृवाचकस्य प्रयोगः भवतु कार्यं करिष्यता छात्रेण सह तौ गच्छतः
करिष्यत्यां किम किम इदानीम एक वचने एव नव रूपाणि भवद्भिः निर्मातव्यानि वर्तन्ते। तृतीया विभक्तेः एक वचने नव रूपाणि, तदनन्तरं द्विवचनेपि नव रूपाणि, बहुवचनेपि नव रूपाणि। अवगतवान् अहं किं कथयामि? एवं खलु? तदा भवताम् अभ्यासः भविष्यति खलु। केवलम एकम कर्तृबोधकम पदम वाक्ये प्रयुज्य ह्यः अभ्यासः जातः खलु। तर्हि भवतां मुखात् संस्कृतं निर्गच्छेत्, संस्कृते अभ्यासः भवेत् इति अत्यधिक वाक्यानां प्रयोगः करणीयः खलु। अतः एकस्याः विभक्तेः एकवचने नवरूपाणि, द्विवचनेपि बहुवचनेपि नवरूपाणि, तर्हि सप्त विभक्तयः वर्तन्ते खलु। तर्हि एकस्यां विभक्तौ यदि नवरूपाणि भवन्ति चेत् 9 into 7 सप्त 63 भविष्यति। अस्तु, पुनः तृतीया विभक्तौ एकवचने कार्यं करिष्यता छात्रेण सह सह गच्छति। वदतु वदतु। कार्यं करिष्यता छात्रेण सह तौ गच्छतः। कार्यं करिष्यता छात्रेण सह त्वं गच्छसि। कार्यं करिष्यता छात्रेण सह यूयं गच्छतः। कार्यं करिष्यता छात्रेण सह आवां गच्छामः। कार्यं करिष्यत्यां छात्राभ्यां सह सह गच्छति। कार्यं करिष्यत्यां छात्राभ्यां सह ते गच्छन्ति। अत्र आगच्छ, अत्र आगच्छ। पृष्ठे सेते। कार्यं करिष्यत्यां छात्राभ्यां सह युवां गच्छतः। कार्यं करिष्यत्यां छात्राभ्यां सह अहं गच्छामि। कार्यं करिष्यत्यां छात्राभ्यां सह वयं गच्छामः। कार्यं करिष्यद्भिः छात्रैः सह तौ गच्छतः। कार्यं करिष्यद्भिः छात्रैः सह त्वं गच्छसि। कार्यं करिष्यद्भिः छात्रैः सह यूयं गच्छतः। कार्यं करिष्यद्भिः छात्रैः सह आवाम गच्छामः। कुर्वते न करिष्यते करिष्यते करिष्यद्भिः करिष्यते करिष्यते चतुर्थी कार्यं करिष्यते छात्राय
त्वं खाद्यं सः ददाति इदानीं सः सः खाद्यं ददाति हा पुनः पुनः कार्यं करिष्यते छात्राय सः अन्नं ददाति दत्तः छात्राय ते ददासि हा कार्यं करिष्यते छात्राय युवां अन्नं ददितः कार्यं करिष्यते छात्राय अहम् अन्नं ददामि कार्यं करिष्यद्भ्यां छात्राभ्यां तौ अन्नं भवान् न वदति स्म करिष्यद्भ्यां छात्राभ्यां त्वम् अन्नं ददासि करिष्यद्भ्यां छात्राभ्यां अहम् अन्नं करिष्यद्भ्यः छात्रेभ्यः सः अन्नं ददाति कार्यं करिष्यद्भ्यः छात्रेभ्यः ते अन्नं ददति कार्यं करिष्यद्भ्यः छात्रेभ्यः युवां कार्यं करिष्यद्भ्यः छात्रेभ्यः अहम् अन्नं ददामि कार्यं करिष्यद्भ्यः छात्रेभ्यः वयम् अन्नं दद्मः वद हा पृष्ठे सः न वदति किमर्थम् कुपितः अस्ति भवान् वदतु उत्साहेन वदतु हा कार्यं करिष्यतः छात्रा तौ धनं गृह्णीतः गृह्णीतः हा कार्यं करिष्यतः छात्रा त्वम् अन्नं गृह्णासि करिष्यतः छात्रा यूयम् अन्नं गृह्णीत कार्यं करिष्यतः छात्रा अहम् अन्नं गृह्णीव करिष्यद्भ्यां
छात्राभ्यां सह अन्नं गृह्णाति द्विवचने करिष्यभ्यां छात्राभ्यां अहम पठामि तदनन्तरं शृणोमि सः पठति तदनन्तरं सः शृणोति अत्र ग्रह धातु योगे पंचमी कृता खलु यस्मात् पठ्यते ततः अपि पंचमी भवति यस्मात् श्रूयते ततः अपि पंचमी भवति अतः एकस्यैव धातोः प्रयोगः मा भवतु पठ धातोः श्रु धातोः प्रयोगः अपि भवतु एवं खलु तर्हि द्विवचने पंचमी द्विवचने पठ धातोः प्रयोगः बहुवचने श्रु धातोः एवं खलु तर्हि अस्तु सः पठति पूर्वं भवतु पठति हाँ कार्यं करिष्यभ्यां छात्राभ्यां तौ पाठं पठतः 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 हाँ पुनः मध्ये विरामः न करणीयः करिष्यभ्यां छात्राभ्यां तौ पठतः कार्यं करिष्यभ्यां छात्राभ्यां त्वं पाठं पठसि पठतः पठतः हाँ कार्यं करिष्यभ्यां छात्राभ्यां यूयं पाठं पठतः करिष्यभ्यां छात्राभ्यां आवां पाठं पठावः कार्यं करिष्यद्भ्यः छात्रेभ्यः सह धनं शृणोति हाँ हाँ शृणुतः हाँ कार्यं करिष्यद्भ्यः छात्रेभ्यः ते गीतं शृण्वन्ति कार्यं करिष्यद्भ्यः छात्रेभ्यः युवां गीतं शृणुतः कार्यं करिष्यद्भ्यः छात्रेभ्यः अहं गीतं शृणोमि कार्यं करिष्यतः छात्रस्य आवाम इति प्रयोगः कृतः हाँ हाँ न, व- हाँ षष्ठी एकवचने करिष्यतः छात्रस्य पुस्तकं तौ पठतः कार्यं करिष्यतः छात्रस्य पुस्तकं त्वं पठसि कार्यं करिष्यतः छात्रस्य पुस्तकं यूयं पठतः कार्यं करिष्यतः छात्रस्य पुस्तकं आवां पठावः
कार्यं करिष्यतोः छात्रयोः पुस्तकं सः पठति। करिष्यतोः छात्रयोः पुस्तकं ते पठन्ति। कार्यं करिष्यतोः छात्रयोः पुस्तकं युवा पठतः। कार्यं करिष्यतोः छात्रयोः पुस्तकं यूयं पठतः। कार्यं करिष्यतोः छात्रयोः पुस्तकं वयं पठामः। करिष्यतां छात्राणां पुस्तकं तथाम ते वदन्ति। यानी पठति पठति इत्यस्य प्रयोगः जातः खलु। वदन्ति कार्यं करिष्यतां छात्राणां कथां अहं वदामि। कार्यं करिष्यतां छात्राणां कथां यूयं वदतः। करिष्यतां छात्राणां कथां कार्यं करिष्यति छात्रे एकामपि त्रुटिं न पश्यामि। तर्हि पश्यति इत्यतः भवतु। कार्यं कर गुणाः सन्ति इति ह्यः प्रयोगः जातः खलु। यदि सैव प्रयोगः अत्रापि भवति चेत् बुद्धेः व्यायामः न भवति। कार्यं करिष्यति छात्रे सः एकामपि त्रुटिं न पश्यति। कार्यं करिष्यति छात्रे ते एकामपि त्रुटिं न पश्यन्ति। कार्यं करिष्यति छात्रे युवा एकामपि त्रुटिं न पश्यतः। कार्यं करिष्यति छात्रे अहम् एकामपि त्रुटिं न पश्यामि। करिष्यतोः छात्रयोः तौ एकामपि त्रुटिं न पश्यतः। कार्यं करिष्यतोः छात्रयोः त्वं
करिष्यतोः छात्रयोः यूयम् एकामपि त्रुटिं न पश्यत। कार्यं करिष्यतोः छात्रयोः अहम् एकामपि त्रुटिं न पश्यामि। कार्यं करिष्यत्सु छात्रेषु बहवः करिष्यत्सु छात्रेषु ते एकामपि त्रुटिं न पश्यन्ति। छात्रेषु युवा एकामपि त्रुटिं न पश्यतः। छात्रेषु अहम् एकामपि त्रुटिं न पश्यामि। कार्यं करिष्यत्सु छात्रेषु वयम् एकामपि त्रुटिं न पश्यामः। हाँ, केवलम एकस्यां विभक्तौ विचिन्त्य वक्तव्यम्। एतावत् पर्यन्तम् अभ्यासः जातः खलु। एकस्यां विभक्तौ एकं रूपं गृहीत्वा कति वाक्यानि भवितुमर्हन्ति? एकाशीति वाक्यानि। एक शब्द को लेकर के एक विभक्ति में 81। एकस्यां विभक्तौ कथं भवति इति एकस्यां विभक्तौ करिष्यन् इत्यस्य प्रयोगः भवद्भिः करणीयः, क्रियताम्। किसी एक में प्रयोग करके बताओ ना मुझे। सः कार्यं करिष्यन् अस्ति। द्वितीया विभक्तौ भवतु। करिष्यन् अस्ति इत्यस्य विषये तु मया उक्तमेव। द्वितीया विभक्तौ तृतीया विभक्तौ एकं रूपं वदतु। करिष्यन्तं छात्रं सः पश्यति। तर्हि सः तौ ते त्वं युवां युवम् अहम् आवां वयम् इति लट् लकारे नवरूपाणि। लृट् लकारे करिष्यन्तं छात्रं सः द्रक्ष्यति। लृट् लकारेपि नवरूपाणि। एवं लेट् लकारं विहाय करिष्यन्तं युद्धं करिष्यन्तं वानरं रामः ददर्श। युद्धं करिष्यन्तं राक्षसं राम लक्ष्मणौ ददर्शतुः। एवं खलु। तर्हि नव लकारेषु कति क्रियापदानि वर्तन्ते? 81। तर्हि एकं करिष्यन्तम् इति शब्दमादाय कति वाक्यानि भविष्यन्ति? 81। पुनः द्विवचने करिष्यन्तौ इति शब्दमादाय करिष्यतः बहुवचने द्वितीया इति शब्दमादाय। तर्हि एकस्यां विभक्तौ करिष्यन् इति शब्दस्य यदि त्रिषु वचनेषु रूपं चिन्तयामश्चेत् 81 रूपाणि भविष्यन्ति। तर्हि आहत्य 200। तर्हि 2 4 3 एकस्यां विभक्तौ रूपाणि भवन्ति।
तर्हि सप्त विभक्तयः सन्ति खलु, सप्त विभक्तिषु एकस्य शब्दस्य कति रूपाणि भविष्यन्ति? शीघ्रं वद। एकेन वक्तव्यम्। 1 0 1 एवं। तर्हि यदि 5-10 तु भवत्येव खलु, तर्हि एकस्य शब्दस्य सप्त विभक्तिषु केवलं पुल्लिङ्गे 17 वाक्यानि अभवन्। स्त्रीलिङ्गे तर्हि 17 शतेन योजितं 17 तर्हि 34 इत्युक्ते 3400 एवं खलु। एवमेव क्लीवलिङ्गेऽपि तावन्ति एव वाक्यानि। तर्हि मया किम् उक्तम् आदौ? एकैकं शब्दमादाय 3000, किन्तु ततोपि वर्धितम् अस्ति। वर्धितं वर्तते न वा? अतः तेषां सर्वेषां शब्दानां वाक्यानाम् अस्माभिः प्रयोगः क्रियते, अस्माभिः ज्ञायते, किन्तु तानि वाक्यानि मुखे नागच्छन्ति। अतः तानि वाक्यानि मुखे अत्र भवतां कश्चन क्लेशः जायमानः वर्तते। एतेषां वाक्यानां प्रयोगे क्लेशः जायमानः अस्ति अस्ति। हाँ वदतु। किं किं किं? लुट्लकारस्य प्रयोगः। एवं एवं। यदा भविष्यकालः द्विविधः, अद्यतनः अनद्यतनः एवं खलु। तर्हि इदानीं लुट्लकारस्य प्रयोगः करणीयः वर्तते। लुट्लकारस्य प्रयोगः कुत्र भवति? अनद्यतने भविष्यति अर्थे एवं खलु। उद्योगं करिष्यन्तं मां भवान् द्रष्टा। द्रष्टा द्रष्टारौ द्रष्टारः, द्रक्ष्यति इत्यस्य स्थाने द्रष्टा एवं खलु। उद्योगं करिष्यन्तं मां भवान् द्रष्टा। उद्योगं करिष्यन्तं मां भवान् स्वगृहं गंता। उद्योग करने वाले मुझको तुम अपने घर ले जाओगे। न ज्ञातवा? उद्योग करने वाले मुझको, भवान उद्योगं करोति, अग्रिम दीपावल्यां कश्चन भवतां सखा वर्तते, स स्वकीयं गृहं भवतः नेष्यति। तदा सः कालः अद्यतन वर्तते अनद्यतन भविष्यत् कालो वा? अनद्यतन भविष्यत् काले कस्य लकारस्य प्रयोगः? लुट् लकारस्य। तर्हि लुट् लकारस्य गम धातोः किं रूपं? गंता। तर्हि उद्योग करने वाले आपको, संस्कृत पढ़ने वाले आपको, संस्कृतम पठिष्यतः भवतः भवतः रामः स्वगृहं गंता। वाक्य प्रयोगः भविष्यति न वा? तर्हि लुट्लकारस्यापि प्रयोगः भविष्यति, आशीर्लिङ्ग् लकारस्यापि प्रयोगः भविष्यति। किं किं किं? णिच् क्रियताम्। गमयिता मम गंता भवति, गमयिता भवति, कर्ता भवति, द्रष्टा भवति इत्यत्र नाग्रहः। लुट् लकारस्य प्रयोगः कथं भवति इति अनद्यतन भविष्यति अर्थेपि
क्षत्रि प्रत्ययांतम शब्दम योजयित्वा प्रयोगः भवितुम अर्हति। एवं खलु? अतः एवं न अद्यतन अनद्यतन इत्युक्ते गतरात्रेः 12 वादनात् आरभ्य आगमिन्याः रात्रेः 12 वादनपर्यन्तं यः कालः स अद्यतनकालः, तद्भिन्नः अनद्यतनकालः। एवं खलु? तर्हि इदानीं यदि आत्मने पद धातुः भवति तदा तस्मात् धातोः स्यमान्, वस्तुतः शानच प्रत्यय एव वर्तते, किन्तु अयं शानच प्रत्ययः लृटः स्थाने जायमानः अस्ति, तस्मात् अत्र विकरण प्रत्ययः स्य भवति, तेन मा आन इत्यस्य स्थाने स्यमान इति भवति। अत्र ये उभय पदि धातवः वर्तन्ते तेभ्यः धातुभ्यः क्षत्रि प्रत्ययः अपि भविष्यति, शानच प्रत्ययः अपि भविष्यति। यथा क्री धातु, क्री धातोः क्षत्रि प्रत्ययः अपि भवति एवञ्च क्री धातोः शानच प्रत्ययः। एवमेव यदा लृटः स्थाने सत्संज्ञकौ प्रत्ययौ भविष्यत तदा क्री धातोः स्यत्रि प्रत्ययः एवञ्च क्री धातोः स्यमान प्रत्ययः। इदानीं क्री धातोः स्यत्रि प्रत्ययं कृत्वा, प्रत्ययः वर्तते क्षत्रि एव, किन्तु भवताम् अवगमनाय विकरण सहितः अपि प्रत्ययः अस्ति इति धिया स्यत्रि प्रत्ययं योजयित्वा रूपाणि निर्मितानि, तेषां निर्मितानां रूपाणां वाक्ये प्रयोगस्य कृतः। इदानीं स्यमान प्रत्ययं योजयित्वा प्रयोगः करणीयः। एवं खलु? तर्हि क्री धातोः विकल्पेन क्षत्रि प्रत्ययः सानच प्रत्ययश्च लृट स्थाने भवितुं शक्नुतः। इदानीं यदा सानच प्रत्ययः भवति तदा करिष्यमाण किं रूपं भविष्यति? तस्य राम शब्दवत् रूपं। तर्हि रूपं चालयन्तु। इदानीं वाक्य प्रयोगः सः कार्यं करिष्यमाणः वर्तते। अस्ति ते त्वं इदानीं द्वितीया विभक्तौ प्रयोगं कुर्वन्तु। अहं सः इत्यतः भाषायाम् अर्थः कः भविष्यति?
छात्र को वह देख रहा है। अस्तु, तर्हि वाक्य प्रयोगः भवतु। ते कः उक्तवान् न विचिन्त्य तौ पूर्वं प्रयोगः जातः खलु। इदानीमपि भवन्तः यदि त्रुटिं करिष्यन्ति चेत् बुद्धेः परिष्कारः न भविष्यति, एवं खलु। अतः विचिन्त्य किञ्चित् उत्साहेन सावधानतया यत्नेन च वाक्यानां प्रयोगः करणीयः। अत्र इतः परम अन्ते यत् क्रियापदं भवति खलु, तत् क्रियापदं लिट् लकारस्य योजनीयं। लट् लकारस्य प्रयोगस्तु पूर्वतः भवत्येव, इदानीं लट् लकारस्य प्रयोगः न करणीयः। तृतीयायां विभक्तौ लिट् लकारस्य, चतुर्थ्यां विभक्तौ विधिलिङ् लकारस्य, पंचम्यां लङ् लकारस्य, एवं परिवर्तनं कृत्वा प्रयोगः भवतु। न ज्ञातवान्? कार्यं करिष्यता छात्रेण सह कार्यं करिष्यमाणेन छात्रेण सह सह गमिष्यति, एवं खलु। गमिष्यतः लिट् लकारस्य प्रयोगः। इदानीं लट् लकारस्य प्रयोगः भूयसः जातः वर्तते, इदानीं लिट् लकारस्य प्रयोगः करणीयः। अस्तु अस्तु।
पठति अथवा पश्यति, द्रक्ष्यति, द्रक्ष्यति इत्यस्य प्रयोगः भवतु। हाँ। दास्यति, हाँ बदा तौ दास्यतः, हाँ इदानीं इदानीं विधिलिङ्गलकारस्य प्रयोगः दद्या, हाँ
अस्य वाक्यस्य हिन्द्यां कः अर्थः? कार्यम, कार्य करने वाले छात्रों को मुझे अन्न देना चाहिए। हाँ, हम लोगों को देना चाहिए। कार्य कर रहे छात्रों को हम लोगों को अन्न देना चाहिए। एवं खलु तस्य कृते अयम् अनुवादः। अग्रे अग्रे हाँ वदतु वदतु वदतु। करने वाले, हाँ, कार्य करने वाले छात्र, दो छात्र को, द्विवचने अस्ति खलु, कार्य करने वाले दो छात्र को मुझे अथवा हम लोगों को अन्न देना चाहिए। अवगतम? हाँ, अग्रे। हाँ, हाँ, षष्ठी विभक्तौ। कार्यं करिष्यमानस्य छात्रस्य पुस्तकं सः न नयति न। इदानीं लट् लकारस्य प्रयोगः जातः, लृट् लकारस्य प्रयोगः जातः, लङ् इत्यस्य प्रयोगः भवतु। अस्तु, अपठत्। तर्हि कार्यं करिष्यमानस्य छात्रस्य पुस्तकं सः अपठत्। दृष्टे भवान् वदतु। न न सः किं किं पुनः किञ्चित् उच्चैः कार्यं यन्त्रे वदतु। कार्यं पठिष्यमानस्य छात्रस्य सः एतैः किमुक्तम्?
अतः सावधानतया श्रोतव्यं वक्तव्यं च, तेन भवतामेव लाभः भविष्यति। एवं खलु? अतः सावधानतया शृण्वन्तु। एतैः किम् उक्तं, किं भवान् वदतु, किम् एतैः किम् उक्तं? भवान् न हाँ द्विवचने प्रयोगः कृतः खलु? हाँ हाँ तर्हि हाँ तर्हि द्विवचने प्रयोगः कार्यं अपठिष्यत्। हाँ तर्हि विद्वांसः अभविष्यन्, अन्यथा वाक्यस्य पूर्णता न भवति खलु? हाँ विद्वान अभविष्य। यदि भवान अतएव पृष्ठे भवान आसीत् खलु, अहम अकथयम अग्रे आगच्छतु, विद्वान अभविष्यम्। लोट्लकारस्य कार्यं करिष्यमाणे छात्रे किं किं सह गुणान् पश्यतु। लोट्लकारस्य इदानीं
पश्य, हाँ, अहं कः उक्तवान्? हाँ, छात्रयोः पश्यतु, हाँ, पश्यामि, हाँ, हाँ, छात्रयोः ठीक कहा उक्तवान्? यं छात्रेषु ते गुणान् पश्यन्तु, छात्रेषु पश्यत, छात्रेषु गुणान् पश्यत, एवं इतः परं स्वः अक्त प्रत्ययम् अक्तवतु प्रत्ययं च वयं पठिष्यामः। तदनन्तरं श्वः एव वदतु। लृटः स्थाने सत्संज्ञकौ प्रत्ययौ विकल्पेन भवतः। अत्र ऑनलाइन मध्ये ये वर्तन्ते भवताम् अवगमः भवति। ऑनलाइन मध्ये ये वर्तन्ते तेषां भवताम् अवगमः भवति न वा? वदतु। किं किं? हाँ हाँ हाँ, शय्यते एवं एवं न, सामान्यतया न भविष्यति। यतोहि भाववाच्यस्य प्रयोगः कथं न भवति? भाववाच्ये तु कर्म न भवति खलु। शय्य इत्यस्य प्रयोगः कदा स्यात्? यदा अहं कर्म स्यात् तदा। किन्तु अकर्मक धातुः वर्तते, कर्म न संभवति खलु। अतः
शय्यते इत्यस्यैव केवलं प्रयोगः। अकर्मक धातु स्थले भाववाच्ये केवलम् एकवचनस्यैव प्रयोगः, द्विवचनादीनां प्रयोगः न भविष्यति। तर्हि भवतां प्रश्नात् द्विवचनादीनां प्रयोगः न भवति चेत् द्विवचनान्त शब्दानां निर्माणमेव कथं व्याकरणेन क्रियते इति प्रश्नः खलु। तदा यदि तत्र कश्चन उपसर्गः योज्यते तदा अकर्मकोऽपि धातुः सकर्मकः भवति। न ज्ञातम्। अधिशेते, अधिशेते वैकुंठम हरिः, हरिना वैकुंठः अधिशय्यते। इदानीं हरिना वैकुंठः अधिशय्यते। अधिसिंहस्थासां कर्म अधिपूर्वाणाम येषाम् आधारः कर्म स्यात्। हरिः वैकुंठम अधिशेते। तर्हि इदानीं यदि अधि उपसर्गः सिंह धातुना सह योजितश्चेत् सकर्मकः जातः। तर्हि इदानीं प्रयोगः भविष्यति अधिशय्यते। एवं खलु। हाँ, इदानीं भवता अहम अधिशय्ये, भवान् सुप्तवान् अस्ति, भवतां शरीरस्य उपरि आगत्य कश्चन भ्रमात् सुप्तवान्, तदा किं भविष्यति? आधारः कः जातः? शरीरम्। तर्हि तदा भविष्यति वाक्यप्रयोगः। न ज्ञातवान्? भवता अहम अधिशय्ये। कदा अयं वाक्यप्रयोगः भवति? भवान् माम् अधिशेते। कर्तृवाच्ये किं रूपं भविष्यति? भवान् माम् अधिशेते। तस्य कर्मणि एवं ज्ञातवान्? एवमेव यदा आवां भविष्यति तदा द्विवचनस्य भवता आवां अधि वयम् अधिशय्यामहे। ज्ञातवान् खलु? तर्हि अस्तु, प्रार्थनया शान्तिमन्त्रेण पाठस्य समाप्तिं कुर्मः। ओम शांति शांति शांति। श्री ओम सत् श्री राम कृष्णार्पणमस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपां शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।